ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः समग्र विश्वे संस्कृत मंदाकिन्याः प्रवाहार्थं गृहीतव्रताः अस्माकं विद्वांसः प्रायशः करोना कालतः आरभ्य अद्यावधि अविच्छिन्न धारया प्रति रविवासरे संस्कृत शास्त्राणां परिचयात्मकम् अध्ययनम् अत्रैव कार्यक्रमे प्रचलति। इयं ज्ञानगंगाधारा प्रायशः वर्षत्रयात् प्राक् एव प्रारब्धा। अद्यावधि भवद्विधानां विदुषां प्रीतिपूर्ण शुभाशीर्वादेन भगवत्याः शारदाम्बिकायाश्च महता आशीर्वादेन कृपाकटाक्षेण अव्याहतगत्या प्रचलिता अस्ति। अस्मिन् क्रमे अद्य अस्माभिः सह संयुक्ताः सन्ति भारतस्य लब्धप्रतिष्ठाः विद्वांसः कवयः आलोचकाः कारयित्री प्रतिभावन्तः भावयित्री प्रतिभावन्तः अलङ्कारशास्त्रस्य तलस्पर्शी विद्वांसः डॉक्टर ननिहाल गौतम महोदयाः। प्रायशः इमे ज्ञातपूर्वाः विद्वांसः सर्वेषां परिचिताः, अतः तेषां विशेषं व्याख्यानं न अपेक्षते। तेषां परिचयात्मकं व्याख्यानं पुनः पुनः उपस्थाप्य पृष्ठपेषणं कर्तुं नाहमिच्छामि। ते तु प्रेमनारायण द्विवेदिनः काव्यकृतिषु गवेषणाधारा इति अमुं विषयम् उररीकृत्य नवीनाम् एव धाराम् उपस्थापयिष्यन्ति। तत्र गवेषकाः सानन्दमेव अमुं विषयम् उररीकृत्य स्वकीयं गवेषणं कर्तुं प्रभविष्यन्ति च इति नास्ति कश्चन सन्देहस्य अवसरः। मन्यः अस्माभिः सह भारतस्य सर्वेषु राज्येषु विद्वांसः संयुक्ताः सन्ति। अत्र अस्माकं संयोजकत्वेन उपस्थिताः सन्ति रायगंज विश्वविद्यालयस्य शाब्दिकाः अर्थशास्त्र विशारदाः काव्य कलैकधनाः प्रशांत कुमार महला महोदयः आचार्य प्रशांत कुमार महला ते तु संयोजकाः सन्ति। भवतां स्वागतार्थं कृतभूरि परिश्रमः। छन्दशास्त्रे तु भीष्मतुल्याः विद्वांसः अस्माकं गुरवः प्रमोद चंद्र मिश्र महोदयाः काव्य माध्यमेन सर्वेषां स्वागतं व्याहरिष्यन्ति। अपि च मंगलवाक्यम् उपस्थापयितुं शृंगेरी प्रदेशात् राजीव गांधी परिसरस्य अस्माकं प्रियतमाः आचार्य दुर्गाशरण रथ महोदयाः अद्य तु ते परीक्षायां सन्ति। एतदर्थं तेषां स्वनामधन्यः शिष्यः विष्णु पाण्डेय महोदयाः अत्र उपस्थितः वर्तते। अत्र उपस्थिताः सन्ति अस्माकं महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य महामान्याः निर्देशकाः। अन्येपि प्रोफेसर पूर्णचंद्र उपाध्याय महोदयाः, गतिकृष्ण महोदयाः, बलभद्र महोदयाः, सुनेली महोदयाः, आसामत अस्माकं रुणिमा शर्मा महोदयाः, दिलीप प्रोफेसर कुलदीप महोदयाः, बहवः विद्वांसः अस्माभिः संयुक्ताः सन्ति। ते पुनश्च आगमिष्यन्ति। इदानीम् अहम् अनुरुन्धे अस्माकं ये संयोजकाः सन्ति आचार्यः प्रशांत कुमार महला महोदयाः ते तु संयोजनं करिष्यन्ति। ततः पूर्वं वैदिक मंगलवाक्येन विष्णु पाण्डेय महोदयाः एव अस्माकं कार्यक्रमस्य निर्विघ्नतां करिष्यन्ति इति मदीया प्रार्थना। विष्णु पाण्डेय महोदयाः सम्प्रार्थ्यन्ते। इदानीं वैदिक मंगलवाक्यम् उपस्थापयन्तु। नमः सर्वेभ्यः। हरिः ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु
तो प्रेखदस्वा मारुतः प्रश्निमातरः शुभञ्जावानो विदथे खोजगमायः अग्निजिह्वा मानवः सूरचक्षसो विश्वे नो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु विर्व्यसेमहि देवहितं जदायुः शतमिन्नु सरदो अन्ति देवा जत्रा नश्चक्रा जरसन्तनूनां पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरेखतायुर्गन्तोः आदित्यर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयि मान्यः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः अर्वाचीन गवेषणा धारा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः वाग्मिनः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरिकृष्ण सत्पथि महोदयाः येषाम् आशीर्वादेन अयं कार्यक्रमः प्रचलति। कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च भवन्तः जानन्ति अस्माभिः सह संयोजिताः सन्ति साहित्यशास्त्रेषु अलङ्कारशास्त्रेषु न केवलं साहित्य अलङ्कारशास्त्रेषु तत्र वेदादिशास्त्रेषु वैद्यकशास्त्रेषु च कृतभरि परिश्रमाः अस्माकम् आचार्याः तलस्पर्शिणः विद्वांसः प्रमोदचन्द्र मिश्र महोदयाः अस्माभिः सह संयोजिताः सन्ति येषां विशिष्टा शैली वर्तते। ते अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण श्लोकमाध्यमेन मङ्गलाचरणं स्वागतं करिष्यन्ति। इति हेतोः ते प्रातस्मरणीयाः गुरवः अस्माकं समेषां भवन्ति। कार्यक्रमस्य प्रारम्भे व्यासश्री परिवार पक्षतः तेषां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति येषां प्रचेष्टया अयं कार्यक्रमः प्रचलति ते भवन्ति अस्माकं समन्वयक महोदयाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः। ते भवन्ति छात्राणां कृते दत्तप्राणाः। छात्राणां कथम् उपकारः भविष्यति तदर्थं ते सदैव यतमानाः सन्ति। भारतवर्षे के कुत्र विद्वांसः सन्ति कस्मिन् विषये ते कार्यं कुर्वन्ति एतत् सर्वम् अन्विष्य प्रतिरविवासरं तान् आहूय छात्राणाम् उपकारार्थं ते इमं कार्यक्रमम् अनुष्ठापयन्ति उपस्थापयन्ति। इति हेतोः व्यासश्री परिवार पक्षतः तेषामपि आदौ अहं स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अद्य आधारपुरुषरूपेण ये अत्र विराजन्ते ते भवन्ति मध्यप्रदेशे सागर इत्याख्ये स्थाने तत्र डॉक्टर हरि सिंह गौर केन्द्रीय विश्वविद्यालयस्य साहित्य विभागस्य सहायक आचार्याः ननिहाल गौतम महोदयाः। अद्य तेषाम् आलोच्य विषयः वर्तते पंडित प्रेमनारायण द्विवेदिनः काव्यकृतिषु गवेषणाधाराः।
इमे आचार्याः महान्तः विद्वांसः भवन्ति। तत्र 15 वर्षाणि उच्चशिक्षायाम् येषां शैक्षणिकानुभवः अस्ति। संस्कृतसाहित्यशास्त्रे येषाम् अबाधा गतिः वर्तते। इमे एमए परीक्षायाम् अपि च कलाशङ्काये सर्वान् अङ्कान् प्राप्य तत्र स्वर्णपदकद्वयं प्राप्तवन्तः। स्वामी विवेकानंद युवा सम्मानेन अपि इमे सम्मानिताः सन्ति। 8 पुस्तकानि येषां प्रकाशितानि सन्ति। शताधिकाः शोधप्रबन्धाः अपि प्रकाशिताः। एतदतिरिक्तं बहूनि अनुवादपुस्तकानि, कथा कवितापुस्तकानि अपि प्रकाशितानि सन्ति। अपि च तत्र विभिन्नायाः तत्र गवेषणाशाखायाः गवेषणा अनुष्ठानस्य इमे सदस्याः भवन्ति। अतः महदीदं सौभाग्यम् अस्माकम् आमन्त्रणं स्वीकृत्य ते अद्य अस्माभिः सह संयोजिताः सन्ति इति हेतुः व्यासश्री परिवार पक्षतः तेषाम् अपि अहं स्वागतं करोमि। पुनश्च अस्माकम् अद्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं ये अत्र मङ्गलाचरणं कृतवन्तः तेषामपि अत्र व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। भवन्तः सर्वे जानन्ति अस्माकम् आचार्याः सभापतयः आचार्याः हरेकृष्ण शतपथी महोदयाः कार्यक्रमस्य प्रारम्भे अत्र अस्य कार्यक्रमस्य उद्देश्यं रहस्यं बीजं ते उपस्थापयन्ति। ते यद्यपि बहु कार्यव्यस्ताः सन्ति तथापि अस्माकम् आमन्त्रणं स्वीकृत्य अद्य अत्र उपस्थिताः सन्ति इति हेतुः तेषां महोदयानामपि पुनः एकवारं कृतज्ञतां व्याहरामि। तर्हि आगच्छन्तु कार्यक्रमस्य प्रारम्भे अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतीकर्तुम् इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यान् प्रमोद चन्द्र मिश्र महोदयान्। आचार्यः। चतुर्मुख मुखम्भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परमवन्दनीयाः अध्यक्षपादाः उपस्थिताः विश्वविश्रुताः विद्वांसः अस्माकं परमं सौभाग्यं व्यासश्री नामकम् अनुष्ठानमिदं प्रति रविवासरं नवीनं कार्यम् उपस्थापयति। न केवलं एतत् अपितु अस्यानुष्ठानस्य अपरमपि वैशिष्ट्यं वर्तते यत् यथाकालं कार्यं प्रारभते यथावसरं पूर्णतामेति च। एवं भूता या अपूर्वा धारा प्रचलति तत्र हेतुभूताः सन्ति अस्माकं सर्वेषां माननीयाः विद्वांसः कुलपति प्रवराः आचार्याः येषां दिग्दर्शनेन ईदृशः विश्वविख्यातः अनुष्ठान विशेषः प्रचलति यत्र सर्वे संस्कृतप्रेमिणः संस्कृतानुरागिणः विश्वविख्याताः शास्त्रविशारदाः विद्वत्तल्लजाः समन्विताः भवन्ति। अतः तादृशानां विद्वद्वराणाम् अध्यक्षवर्याणाम् आदौ कार्यारम्भे वयं स्वागतं कुर्मः। न जानन्ति भवन्तः एते यदा बाल्यकाले स्वकीयं वक्तव्यम् उपस्थापितवन्तः सर्वे विद्वांसः एतान् दृष्ट्वा चिन्तितवन्तः किं एते आदिशंकराचार्य महोदयाः आगताः वा एवं भूतानां विद्वद्वराणाम् उपस्थापन कौशलं वीक्ष्य पुनश्च शास्त्र तर्कधी विचारणां दृष्ट्वा सर्वे विस्मिताः आदिशंकराचार्य रूपेण इमं एतान् विद्वत् प्रवरान् अमन्यन्त। सर्वे विबुधाः सर्वासु सभासु। न केवलं एतत् अपितु समग्रे धरणीतले यदा एतेषां व्याख्यानं प्रारब्धं तदा धीमन्तः चिन्तितवन्तः किं
स्वामी विवेकानंद आगत वा बाल्यकालात् एवं भूता प्रसिद्धि आदि शंकराचार्य रूपेण विवेकानंद रूपेण च अस्माभिः प्रसिद्धि श्रुता तदर्थं तादृशानां विद्वद्वराणां आध्यक्ष्यं वयम् अत्र पश्यामः अनुभवामः आशीर्वादं च प्राप्नुमः तेषां विद्वद्वराणां मार्गदर्शनेन एवं भूतं विश्वविख्यातं अनुष्ठानं निरवच्छिन्नतया प्रचलति अतः तेषां वयं स्वागतं कुर्मः। आदिशंकर रूपाजे विवेकानंद भास्वरः बाल्यात् सुस्वागतं तेषां श्रीहरे कृष्ण धीमताम्। जे बाल्यात् आदिशंकर रूपः विवेकानंदवत् भास्वरः आसन् ते अस्माकं सौभाग्यात् ज्ञातिरेव अध्यक्षाः सञ्जाताः वयं तेषां स्वागतं सुस्वागतं कुर्मः। कार्यारम्भे आदिशंकर रूपाजे विवेकानंद भास्वरः बाल्यात् सुस्वागतं तेषां श्रीहरे कृष्ण धीमताम्। पुनश्च अद्य विषयः वर्तते अर्वाचीन काव्य व्याख्यानमालायाः 86तमे भागे पंडित प्रेमनारायण द्विवेदिनः काव्यकृतिषु गवेषणाधारा। केते प्रेमनारायण द्विवेदिनः किं तेषां वैशिष्ट्यं किं तेषां गौरवं माधुर्यं सौन्दर्यम् एतत् सर्वम् उपस्थापयिष्यन्ति अद्य आधारपुरुषाः नौनिहाल गौतम महाभागाः एवं भूतानां विद्वद्वराणां आधारपुरुषाणां कार्यारम्भे वयं स्वागतं कुर्मः। विद्या विनोदिनां काव्या नन्दास्वादि विवेकिनां स्वागतं नवनिहालानां गौतमाख्य सुमेधसा। जे समन्वयक रूपेण समन्वयन कार्यं कुर्वन्ति बुद्धेश्वर षडङ्गिनः जानन्ति भवन्तः तेषां न वर्तते भोजनम् अथवा न वा जलपानम्। अरे कथं भोजनं भविष्यति कथं वा जलपानं भविष्यति यदा ते खादन्ति चिन्तयन्ति आगामि रविवासरे किं कर्तव्यं के भविष्यन्ति आधारपुरुषाः कीदृशः विषयः चेतव्यः। तस्मिन् समये भोजन कालेपि सर्वदा इयं चिन्ता पान कालेपि इयं चिन्ता एका एव चिन्ता इदं अनुष्ठानं व्यासश्री नामकं कथं रविवासरे यथा समयं प्रारप्स्यते उपयुक्तः विषयश्च निर्वाचितः स्यात् तदर्थं जे पान भोजनादिकं विस्मरन्ति समन्वयन कार्यार्थं जैस्त्यक्तं भोजनादिकं सादरं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। अत्र संयोजक पदे सन्ति प्रशांत कुमार महला महोदयाः जे निरन्तरं श्राम्यन्ति अद्य कीदृशः विषयः को वा वक्ता को वा आधारपुरुषः के विश्वविश्रुताः विद्वांसः अत्र संयुक्ताः भवन्ति ते किमपि न जानन्ति हठात् पश्यन्ति यं भवति अद्य कार्यधारा तदनुसारेण संयोजनं कर्तव्यम्। अतः तेषां संयोजकानां श्री प्रशांत कुमार महला महाभागानां वयं स्वागतं कुर्मः। संयोजक पदे स्थित्वा जे श्राम्यन्ति निरन्तरं सस्नेहं स्वागतं तेषां प्रशान्ताभिदधीमताम्। पुनश्च एतत् केवलं न समग्रं विश्वम् अपेक्षते कदा रविवासरः भविष्यति। अरे किमर्थम् अपेक्षते न अस्मिन् रविवासरे वयं कस्यचित् नवीनस्य आचार्यस्य अपूर्वां कृतिं श्रोतुं क्षमाः भविष्यामः। अस्माकं सभापतीनां कृते अस्माकम् आचार्याः कथितवन्तः यदा इमे बाल्यावस्थायां कुत्रचित् सभायां किमपि कथयन्ति स्म तत्र श्रोतॄणां मनसि सन्देहः भवति किम इमे आदि शंकराचार्याः
अथवा विवेकानंद महोदयाः साक्षात् स्वशरीरेण अत्र उपस्थिताः सन्ति। तर्हि अस्माकम् आचार्याणाम् उपमादि अलङ्कार प्रयोगे कीदृशं ज्ञानं वर्तते अस्मिन् विषये कथनस्य आवश्यकता नास्ति। भवन्तः सर्वे श्रुतवन्तः, इमे भवन्ति अस्माकम् आचार्याः। अस्तु, तर्हि अस्माकम् आचार्याणां कृते व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि इदानीम् आगच्छन्तु अस्माकं सभापतयः ये भवन्ति आदि शङ्कराचार्य सदृशाः अपि च विवेकानन्द सदृशाः ते अत्र उपस्थिताः सन्ति। अस्माकं समेषां कृते ते आशीर्वचनं दास्यन्ति, अपि च कार्यक्रमस्य बीजं ते अत्र उपस्थापयिष्यन्ति। आचार्यः। धन्यवादाः प्रशान्त महला महोदयाः। सर्वेभ्यः नमो नमः। अत्र ये उपस्थिताः ये संयुक्ताः जे प्रत्यक्ष रूपेण परोक्ष रूपेण अथवा अप्रत्यक्ष रूपेण वा अपरोक्ष रूपेण व्यासश्री परिवारेण सह अद्य संयुक्ताः तेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः कृतज्ञतां विनिवेदयामि। बुद्धेश्वरः अत्र विद्यते, बहवः अस्माकम् अनुसन्धातारः विद्यार्थिनः विद्वांसः अपि विद्यन्ते। भारतवर्षस्य सर्वेभ्यः स्थानेभ्यः अत्र विद्वांसः समवेताः। सम्प्रति अस्माकम् आशु कवयः विशिष्टाः अलङ्कारिकाः साहित्य विद्या विशारदाः आचार्य प्रमोद चंद्र मिश्र महोदयाः अस्माकं विषये उक्तवन्तः। विवेकानंद सदृशाः अथवा शंकराचार्य सदृशाः महला महोदयाः अपि तदेव उक्तवन्तः। किन्तु अहं कथयामि, अयम् अलङ्कारः न उपमा अलङ्कारः, अपि तु भ्रान्तिमान् एव भवति। इयमेव भ्रान्तिः अस्माकम्। अतः तादृशी अहं तु सामान्यः वराकः एव। विवेकानन्दस्तु महान्, शंकराचार्यस्तु अतीव महान्। अष्टवर्षे चतुर्वेदान्, द्वादशे सर्वशास्त्रकृत्, षोडशे कृतवान् भाष्यं जगात् इति शंकराचार्यः। 300 ग्रन्थाः शंकराचार्य महोदयाः भवन्ति। विवेकानन्दः न केवलं भारतवर्षस्य अपि तु समग्र विश्वस्य ते ज्योतिष्मन्तः एव ऋषयः मुनयः ते योगिनः भवन्ति। भवतु एतदेव सूचयति अस्माकम् आशु कवीनाम् आलङ्कारिक प्रवरणानां प्रमोद चंद्र मिश्र महोदयानां स्नेहाधिक्यम्। अत्र अस्माकं सर्वेषाम् एव अभिनन्दनीयः भवति ननिहाल गौतम महोदयः, यः सागर विश्वविद्यालयतः एव आगत्य अस्मान् अद्य प्रबोधयति। सागर विश्वविद्यालयः एव वस्तुतः सागर ज्ञानस्य सागर सदृशः। अत्र संस्कृत विभागः अतीव समृद्ध विभागः भवति। सम्प्रति अयं केन्द्रीय विश्वविद्यालयः भवति। अस्माकं परमं सौभाग्यम्। आचार्य ननिहाल गौतम महोदयाः अद्य आधार पुरुष रूपेण प्रेम नारायण द्विवेदी, पंडित प्रेम नारायण द्विवेदी महोदयानां काव्यकृतिषु अनुसन्धानस्य धारा, गवेषणायाः धारा इति विषयम् आधारीकृत्य ते स्वकीयम् अभिभाषणं प्रदास्यन्ति। प्रेम नारायण द्विवेदी महोदयाः महान्तः कवयः, महान्तः सहृदयाः, रसिकाः, रचयितारः भवन्ति, आलङ्कारिकाः, साहित्यिकाः, काव्यकाराः। अतः तेषां कृतिषु कदाचित् गवेषणा प्रचलति, प्राचलत् अपि तु अग्रे अपि प्रचलिष्यति। अतः आधुनिक युगे जे आलङ्कारिकाः कवयः भवन्ति ते तु तत्र विशिष्टरूपेण काव्यरचनां कुर्वन्ति। तेषां रचनासु किमपि वैशिष्ट्यम् अस्माभिः अनुभूयते। तस्य तादृशस्य वैशिष्ट्यस्य उद्घाटनमेव अस्माकं व्याख्यानधारायाः एव मुख्यम् उद्देश्यं भवति। भवतु यत् विशेषत्वम् अस्ति, यत् मौलिकत्वम् अस्ति प्रेम नारायण द्विवेदी महोदयानां काव्यकृतिषु, तस्य मौलिकत्वस्य
पाठनम् अद्य अस्माकं परम आदरणीयः ननिहाल गौतम महोदयः एव करिष्यति। तदर्थं पुनरेकवारं व्यासश्री परिवार पक्षतः अहं कृतज्ञतां विनिवेदयामि। सुहृदः अस्माकं सर्वेषां समक्षम् एकमिव आह्वानं भवति, चैलेंज भवति, यत् सम्प्रति जानि जानि काव्यानि अस्माकं विद्वद्भिः कविभिः क्रान्तदर्शिभिः विरच्यन्ते, तेषां काव्यानां संस्कृतकाव्यानां संस्कृतग्रन्थानां पुनः इतः पूर्वमपि ये ग्रन्थाः विरचिताः काव्यानि विरचितानि तेषां सर्वेषाम् एव का प्रासंगिकता विद्यते समसामयिकसमाजे। एतत् आह्वानं प्रासंगिकतायाः प्रतिपादनमेव अस्माकं मुख्यं कर्तव्यम्। यदि प्रासंगिकतां प्रतिपादयितुं वयं समर्थाः न भविष्यामः, if you fail to establish the relevance of the kavyas or then yes, we lose the battle which we have started for promotion and development of Sanskrit in the contemporary society. तदर्थम् अस्माभिः महान् यत्नः करणीयः, यत् सर्वेषां काव्यानां काचित् रेलेवेन्स् वा प्रासंगिकता विद्यते एव। अद्य एव प्रासंगिकतायाः प्रतिपादनं भविष्यति। सर्वे आधारपुरुषाः तथैव कथयन्ति। सम्प्रति अस्माकं समक्षम् एकम् आह्वानम् अस्ति, यत् भारतवर्षं विश्वगुरुरूपेण विश्वे आदृतं भवतु, पुनश्च भारतवर्षं विकसितं भवतु। विकसित भारतवर्ष निर्माणार्थं, भारतवर्षस्य विश्वगुरुमर्यादा प्रतिपादनार्थं संस्कृत शास्त्राणां, संस्कृत भाषायाः, संस्कृत वाङ्मयस्य, संस्कृत विदुषां महती आवश्यकता विद्यते। अतः व्यासश्री पक्षतः अयं यः प्रयत्नः क्रियते, सः प्रयत्नः सर्वैः अभिनन्दनीयः। एतदर्थं यत् भारतवर्षं विश्वगुरुरूपेण समग्र विश्वमुख्यस्य प्रतिपादयितुं व्यासश्री परिवारस्य यत् योगदानं तत् क्रमशः अविस्मरणीयं भविष्यति। तथैव भारतवर्षम् आध्यात्मिकदृष्ट्या यत् विकसितं भविष्यति तदेव विकासस्य लक्षणम्। तत् विकसितं भारतवर्षमेव यदा वयं पश्यामः तदा व्यासश्री अनुष्ठानस्य परिवारस्य योगदानं वयं कदाचिदपि विस्मर्तुं न समर्थाः भवामः। भवतु अद्य अस्माकं यत् आयोजनं यत् अभिभाषणं भविष्यति तदवश्यमेव विकसित भारतवर्षस्य निर्माणार्थं, विश्वगुरु भारतवर्षस्य निर्माणार्थम्। अत्र इदानीं समयः सञ्जातः। अस्माकम् अद्य ये आधारपुरुषाः सन्ति, आचार्याः ननिहाल गौतम महोदयाः इदानीं सम्प्रार्थ्यन्ते। भवन्तः भवतां विषयम् उपस्थापयन्तु इति। आचार्यः। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। अत्र सभायां उपस्थिताः सभापतयः अस्माकं आदरणीयाः सर्वेषामपि आदरणीयाः आचार्याः हरे कृष्ण शतपथिनः महाभागाः, अस्माकं सभायां विद्यमानाः सुकवयः सहृदयाः आचार्य प्रमोदचन्द्र मिश्र महाभागाः, अत्र संयोजनं कुर्वन्तः डॉक्टर प्रशांत कुमार महला महाभागाः, अस्य संयोजकाः सर्वस्य सूत्रधाररूपेण कार्यं कुर्वन्तः आचार्याः बुद्धेश्वर षडङ्गी महाभागाः, अत्र समुपस्थिताः ममाग्रजाः पंडित पूर्णचंद्र उपाध्याय महाभागाः, अन्येपि ये विद्वांसः अत्र सन्ति, तेभ्यः सर्वेभ्यः मम नमांसि। मान्याः, यथा भवन्तः जानन्त्येव अस्माकं इयं भारतभूमिः पुण्या भारतभूमिः। अत्र नैके विद्वांसः सञ्जाताः, न केवलं संस्कृत जगति अपितु
अन्येषु अपि क्षेत्रेषु भारतभूमिः महापुरुषाणां मनीषिणां पंडितानां कवीनां च जननी वर्तते इति सर्वे जानन्त्येव। अस्यां भारतभूम्याम् अत्र मध्यप्रदेशे हृदयप्रदेशे सागरनगरे सञ्जाताः बहवः सहृदयाः सुकवयः, यथा इदानीमपि भवन्तः जानन्ति एव प्रसिद्धाः सन्ति कविवराः राधावल्लभत्रिपाठिनः। एतेषु कविषु सत्कविरूपेण प्रसिद्धाः महात्मानः पंडित प्रेमनारायण द्विवेदी महाभागाः। ते सत्कवयः सज्जनाः पंडिताः महात्मानः। पंडित प्रेमनारायण द्विवेदिनः राष्ट्रपति पुरस्कृताः, अनुवाद पुरस्कारेण पुरस्कृताः 21,000 पद्यानां कर्तारः सन्ति। यद्यपि तेषां जीवने तेषां यत् साहित्यम् आसीत् तस्य प्रकाशनं नाभूत्, तस्मात् कारणात् ते तथाविधं प्रसिद्धिं न प्राप्ताः जीवनकाले यत् कार्यं तैः कृतम् आसीत्। भारतवर्षस्य अस्मिन् सागरनगरे यत्र अहं स्थितोऽस्मि इदानीम्, अत्र पूर्व्याउटोरी इति स्थाने 79-19 विक्रमाब्दे ज्येष्ठमासे शुक्लपक्षे एकादश्यां तिथौ सोमवासरे तदनुसारं 22-19 क्रैष्टाब्दे तस्य जन्म अभवत्। पिता पंडित प्रेमनारायण द्विवेदी महाभागाः, माता च आसीत् रुक्मिणी देवी। तस्य प्रारंभिकी शिक्षा तु पितुः संरक्षणे अभवत्, किन्तु अनन्तरम् अन्येभ्यः गुरुभ्यः अपि शिक्षा समवाप्ता पंडित द्विवेदी महाभागेन। अत्र सागरनगरे संस्कृत महाविद्यालये धर्मश्री संस्कृत महाविद्यालये तैः शिक्षा प्राप्ता। अनन्तरं सर्वविद्याराजधानीं वाराणसीं ते गताः। तत्र तेषां विविधानां शास्त्राणां गुरवः आसन्। अत्र इदमपि अवधेयं, सम्पूर्णे जीवने तैः गुरूणां विस्मरणं न कृतं। तेषां शास्त्राणां ये गुरवः आसन् ते महान्तः विद्वांसः तदानीन्तने समये। यथा वेदगुरुः श्री भैयालाल शास्त्री वेदाचार्यः, व्याकरणगुरुः पंडित श्री गोविंद प्रसाद शास्त्री, व्याकरणगुरुः श्री सुंदरलाल शास्त्री, व्याकरणगुरुः काशी निवासी पंडित रघुनाथ शर्मा, तत्र न्यायगुरुः स्वामी देवानंद, वेदांतगुरुः स्वामी सच्चिदानंद, नव्यन्यायगुरुः श्री बलराम न्यायाचार्य, नव्यन्यायगुरुः श्री लक्ष्मी नारायण द्विवेदी। एवं प्रकारेण तेभ्यः गुरुभ्यः शिक्षा द्विवेदीवर्यैः समप्राप्ता। अनन्तरं तत्र शास्त्रीम् आचार्य पदवीम् अवाप्य अनन्तरं सागरं प्राप्तः पंडित द्विवेदी महाभागः। तदानीन्तने समये या प्राच्या पद्धतिः आसीत्, तस्मादपेक्षा या मॉडर्न शिक्षा पद्धति, आधुनिकी शिक्षा पद्धतिः या आसीत् तस्य काचित् प्रसिद्धिः अपि च तत्र काचित् उपलब्धिः आसीत्। एतद् समवीक्ष्य पंडित प्रेमनारायण द्विवेदी आधुनिक शिक्षा पद्धत्या तत्र मैट्रिक परीक्षा अनन्तरं BA, MA पुनः अनन्तरं PhD इति उपाधीन् प्राप्तवन्तः। तत्र सम्पूर्णानंद संस्कृत विश्वविद्यालये तदानीन्तने क्वीन्स् कालेजे तत्र छात्रवृत्तिः अपि कविवरैः पंडित द्विवेदीभिः अवाप्ता। एवं प्रकारेण तत्र ये विद्वांसः आसन् तैः द्विवेदीवर्यस्य सम्पर्कः सञ्जातः। तत्र आसन् स्वामी करपात्री महाभागाः, तेषां सान्निध्यम् अपि द्विवेदीवर्यैः सम्प्राप्तं। तत्रैव ये स्वामिनः ये विरक्ताः आसन् तैः अपि सम्पर्कः द्विवेदीवर्यस्य जातः। एवं प्रकारेण तैः शिक्षा अवाप्त्यनन्तरं तत्र वाराणस्यां किञ्चित् वैराग्यम् अपि अनुभूतम् आचार्य द्विवेदी महाभागैः। अतः
किञ्चित् कालं यावत् तैः भ्रमणम् अपि भारतवर्षस्य कृतं। तत्र तत्र मठेषु अथवा मन्दिरेषु अपि ते गतवन्तः। अनन्तरं सागरं प्राप्तः। सर्वविद्यायाः राजधान्याः वाराणस्याः प्रभावः तेषां जीवने आसीदेव। यद्यपि विरक्तिकारणात् कदाचित् स्वान्तः सुखाय तुलसी रघुनाथ गाथा इति मन्त्रं मनसि निधाय मौनसाधक एव सारस्वत साधनायां निरतः। जीवने सहजः, व्यवहारे सरलः, काव्ये सरसः पंडित प्रेमनारायण द्विवेदी प्रथमं तावत् कविः, ततः अनुवादकः। स अनुवादकलायां पारंगतः कविः। अनुवादस्य कृते स्रोतो भाषायाः, लक्ष्यभाषायाः च ज्ञानं, तलस्पर्शि ज्ञानम् अपेक्षितं भवति। द्विवेदीवर्याः मन्ये हिंदी भाषायाः उपभाषाणाम् अत्र संस्कृतभाषायाः च विशेषज्ञाः आसन्। तैः वैदेशिकानाम् अपि कवीनाम् अनुवादः कृतः। अतः मन्ये द्विवेदीवर्यस्य ये वैदेशिकाः आसन् तेषां भाषाभिः अपि सम्पर्कः काचित् आसीत् इति ज्ञातुं शक्यते। तेषां शिष्याः बहवः सन्ति इदानीं सागरनगरे। कदाचित् शिक्षाक्षेत्रे प्राचार्याः, आचार्याः, केचित् पुरोहिताः, केचित् कथावाचकाः, केचित् मन्ये मन्दिरेषु ये पौरोहित्य कर्म कुर्वन्ति ते सन्ति। तेषां वेद अध्ययनेन, वेद अध्यापनेन अपि बहवः अत्र छात्राः लाभान्विताः जाताः। ते अत्र मिलन्ति, स्वानुभवान् कथयन्ति। अतः तैः अनुभवैः बहवः विचाराः तेषां दृष्टिपथम् अपि आयान्ति। यद्यपि पंडित द्विवेदिनः सहृदयाः कवयः, किन्तु यदि जीवने पश्यामः चेत् वज्रादपि कठोराणि मृदूनि कुसुमादपि एतत् तत्र द्रष्टुं शक्यते। कोमलभावाः तेषां जीवनप्रसङ्गे बहवः सन्ति ये दृष्टाः तेषां परिवारजनैः। यथा कारगिल क्षेत्रे युद्धं प्रवृत्तं, तदा कदाचित् कस्यचित् सैनिकस्य दिवं प्रयातस्य वार्ता श्रुता द्विवेदी महाभागैः। सैनिकस्य बलिदानं श्रुत्वा तेषां अश्रुधारा काचित् प्रवाहिता। अनन्तरं तैः कविता अपि तत्र लिखिता। एवं प्रकारेण कोमलभावैः भरिताः द्विवेदी महाभागाः ते कदाचित् वज्रादपि कठोराणि एवमपि ज्ञातुं शक्यन्ते। यथा मल्लविद्यायां निपुणाः, दण्डचालने ते सिद्धहस्ताः, कदाचित् मन्ये असीचालने अपि तेषां गतिः आसीत्। अत्र सागरनगरे ये वृद्धाः सन्ति ते प्रायः कथयन्ति यद् मल्लविद्यायां तेषां अद्वितीया काचित् उपलब्धिः आसीत्। एवं प्रकारेण मन्ये शस्त्रेण रक्षिते राष्ट्रे शास्त्रचर्चा प्रवर्तते इति विचारः तेषां मनसि आसीत्। गोसेवा तेषां जीवने नित्य रूपेण आसीत्। अर्थात् नित्यं प्रति तेषां गोसेवायाः यद् दायित्वं वा कर्तव्यं वा आसीत् आजीवनं प्राचलत्। इदानीमपि गोवंशजाः सन्ति ये द्विवेदीवर्यैः पालिताः आसन्। कृतज्ञता तेषां जीवने विशिष्टा काचित् मन्ये गुणः आसीत्। गुरून् प्रति कृतज्ञता, देवं प्रति कृतज्ञता, देशं प्रति कृतज्ञता, पितॄन् प्रति कृतज्ञता, मातरं प्रति कृतज्ञता तेषां जीवने आजीवनं दृष्टा जनैः। मन्ये रामस्य अपि गुणः अस्ति, धर्मज्ञस्य कृतज्ञस्य। द्विवेदीवर्यस्य जीवने अयं गुणः निश्चितरूपेण आसीत् एव। तैः साहित्यं रचितं, मौलिकमपि अनुवादरूपेण अपि। वस्तुतः विद्याव्यसनिनः
ते रामायणस्य मन्ये अध्ययनशीलाः कवयः आसन्। रचना कर्मणा मन्ये केचन पुरस्काराः तैः लब्धाः। तेषु अपि जीवने तु केवलं विशिष्टरूपेण यः पुरस्कारः प्राप्तः आसीत् महामहिमशाली राष्ट्रपतिभिः प्रदत्तः राष्ट्रपतिपुरस्कारः 5अधिक-2सहस्रतमे वर्षे। कारणं तदानीं तेषां साहित्यं प्रकाशितं नासीत्, अनन्तरं प्रकाशितं जातं, मृत्युपुरान्तं प्रकाशितं जातं। तदनन्तरम् एव रामचरितमानसं श्रीमद् रामचरितमानसम् अवलम्ब्य साहित्य अकादेम्याः देहल्याः अनुवादपुरस्कारः अपि तैः प्राप्तः मृत्युपुरान्तम् एव। तत्र संस्कृतविद्वत्सम्मानः अपि तैः प्राप्तः 2000तमे वर्षे। इदानीं द्विवेदीवर्याणां पौत्रः श्री सूर्यकान्तद्विवेदी तेषां संस्कृतसाधनायाः कुशलसंवाहकः, सः संस्कृतशिक्षकः अपि वर्तते अत्रैव सागर नगरस्य समीपे कस्मिंश्चित् ग्रामे। द्विवेदीवर्याणां महाप्रयाणं 6अधिक-2सहस्रतमे वर्षे अप्रैल मासे 28 दिनाङ्के जातम्। अनन्तरं तेषां संस्मृतौ एका राष्ट्रीया संगोष्ठी अपि संस्कृतविभागेन आयोजिता, आर्षपरिषदा च आयोजिता। प्रतिवर्षं तेषां संस्मृतौ पुण्यस्मृतिः तत्र कार्यक्रमः कश्चन आयोज्यते। एवं प्रकारेण परिचयानन्तरं तेषां यद् अवदानं वर्तते, तेषां ग्रन्थानां परिचयः वर्तते, तदत्र मया इदानीं प्रस्तूयते। मान्याः यद्यपि कवयः ये भवन्ति ते प्रायः आरम्भात् प्रयासं कुर्वन्ति, काव्यं कुर्वन्ति, किन्तु प्रकाशिताः भवन्ति कदाचित् न भवन्ति। पंडित प्रेमनारायण द्विवेदी वर्यैः अपि प्रथमं पद्यं किं विरचितम् इति इदानीं ज्ञातुं न शक्यते, किन्तु यत् प्रकाशितं, यत् कारणात् तेषां प्रसिद्धिः संस्कृतजगति प्रसृता, यत् कारणात् च तैः पुरस्कारः अपि अवाप्तः, तद् आसीत् श्रीमद् रामचरितमानसम्। मान्याः गोस्वामिनः तुलसीदासस्य रामचरितमानस इति हिंदी अथवा अवधी उपभाषायां विरचितं यत् काव्यं वर्तते विश्वप्रसिद्धं तस्य संस्कृतानुवादः, संस्कृतपद्यानुवादः द्विवेदीभिः तत्र कृतः। तस्य रचना 779-तमे क्रैष्टाब्दे कृता, किन्तु प्रकाशनं न जातम्। अनन्तरं तत्र 5अधिक-2सहस्रतमे वर्षे अस्य प्रकाशनं जातम्। भवन्तः ज्ञातुं शक्नुवन्ति कीदृशी तत्र विसङ्गतिः आसीत्। रचनाकालः कियान्, कदा, इदानीं प्रकाशनकालः कदा, किन्तु यज्जातं तज्जातम्। इदं गोस्वामी तुलसीदासेन रचितस्य रामचरितमानसस्य संस्कृत पद्यानुवादं वर्तते। तत्र रामचरितमानसे 57-100 सर्गाः, 14,800-700 पद्यानि च सन्ति। अत्र मन्ये 7,000 पद्यानि सन्ति श्रीमद् रामचरितमानसे। भूमिकायां पद्मश्री पुरस्कृतस्य डॉक्टर रमाकांत शुक्लस्य प्रास्ताविकं विद्यते। अनुवादे छन्दांसि यानि सन्ति तानि विशिष्टानि, यथा श्रद्धरा, शार्दूल विक्रीडित, अनुष्टुप, आर्या, मालिनी, इंद्रवज्रा, उपेन्द्रवज्रा, वसंत तिलका, वंशस्थ, रथोद्धता, भुजंग प्रयात, तोटक, प्रहर्षिणी, पंचचामर, पृथ्वी, द्रुत विलंबित, मंदाक्रांता, शालिनी, पुष्पिताग्रा, स्वागता, शिखरिणी, गीतिका, हरिगीतिकादि छन्दांसि प्रयुक्तानि अत्र अनुवादकर्मणि। अनुवादः अस्य सरसः, रुचिकरः, मर्मस्पर्शी च वर्तते। भाषा
प्रवाहपूर्णा तत्र शब्दचयनम् उपयुक्तं वर्तते, शब्दाडम्बरस्य अभावः वर्तते, तत्र पाण्डित्यप्रदर्शनं नास्ति, भावाभिव्यक्तेः प्रधानता तत्र वर्तते। पंडित द्विवेदी गंभीर अध्येता पुनश्च शास्त्राणां ज्ञाता वर्तते। ते मूल पाठस्य यत् कथ्यं वर्तते तत्र गत्वा तद् बुद्ध्वा तद् अवबोध्य अनन्तरम् अनुवाद पद्येषु अवतारयति। एवं प्रकारेण तस्य अनुवादः कदाचित् मूलपद्यादपि रुचिकरः भवति। यथा रामचरितमानसे तत्र चौपाई वर्तते, मोदमंगलमय संत समाजू जो जग जंगम तीर्थ राजू, राम भक्ति जह सुरसरी धारा सरसई ब्रह्म विचार प्रकारा। मान्याः अनुवादं पश्यन्तु। सतां समाजोऽखिल मंगलाय समोज्ज्वलो जंगम तीर्थ राजः, मंदाकिनी यत्र च राम भक्तिः, सरस्वती ब्रह्म विचारणा च। एवं प्रकारेण तत्र मन्ये बहवः प्रसंगाः यथा अवतारिताः। यदि कश्चन किंचित ज्ञानं रक्षति संस्कृतस्य चेत् अनुवादे अपि मूल पाठस्य रसास्वादं कर्तुम् अर्हति। नीतमहो नयसे नयभो द्रुतमेहि पुनर्विहसन् निकटे, रुचिरं नवनीतयुतं स्वमुखं किल दर्शय संचित पापहरं, भवसिन्धुगतं परिपाहि पुनः किल देहि सुखं हर मे विपदम्। एवं प्रकारेण अत्र सरसानि काव्यानि सन्ति। तत्र मन्ये रतिर्देवादि विषया तत्र भावस्य प्रधानता वर्तते। द्वितीयं खण्डं वर्तते स्फुटकाव्यं नाम। अत्र मौलिक्यः रचनाः द्विवेदीवर्यस्य सन्ति। तत्र 84 रचनाः मौलिक्यः रचनाः अत्र संकलिताः सन्ति। सहृदयानां हृदयाह्लादाय समाजस्य मार्गदर्शनाय अत्र सामर्थ्यशालिन्यः एताः रचनाः। अस्माकं अत्र आदरणीयाः हरे कृष्ण शतपथी महाभागाः अत्र वदन्ति स्म, अत्र प्रासंगिकता अनिवार्य रूपेण स्थापितव्या। वारं वारं तेषां प्रबोधनं नित्यं स्वागतार्हं वर्तते। ते तु अस्माकं सर्वेषां आदरणीयाः। एतासु कवितासु एतत् तथ्यं वर्तते। मन्ये कवितानां प्रासंगिकता अत्र अहं स्थापयिष्यामि। मार्गदर्शनस्य सामर्थ्यं समाजस्य अत्र वर्तते। अत्र ऋतूनाम्, अत्र महापुरुषाणां, महात्मा गांधी प्रभृतीनाम्, अत्र कारगिल युद्ध सदृशानां प्रसंगानाम्, अत्र संवेदनशील ये विषयाः तेषामपि, यथा इदानीं निर्वाचनं प्रचलति, इलेक्शन, तदधिकृत्य अपि आचार्य द्विवेदी महाभागैः सरसा काचित् रचना अत्र कृता वर्तते। नित्यमेव प्रबोधनपरा सा रचना वर्तते। निर्वाचने मन्ये किं किं तत्र चलति, किं किं घटति, तत्सर्वं तत्र वर्तते। यथा मया उक्तं, कारगिल वृत्तान्तं श्रुत्वा तत्र भारतीय सैनिकानां मन्ये बलिदानं श्रुत्वा कदाचित् तेषां हृदयं द्रवीभूतं जातं। तत्र अनन्तरं तैः कारगिल वृत्तान्तम् अधिकृत्य रचना कृता। कारगिल क्षेत्रं कपटाद्रिपुणा निजाधिकारे नीतं, तान् दूरयितुं देशशासकै रक्षाबलमानीतं। तत्र शतघ्नी धरा निगूढाः प्रतिपक्षा विचरन्ति, गुप्तमदृश्याः सुदृढ़ कोष्ठकाद् गुलिकाभिर्
वर्षन्ति। युद्धं ततः प्रवृत्तम् इति तत्र सुदीर्घा कविता द्विवेदीवर्यस्य वर्तते। अनन्तरं तत्र मदिरापानस्य दुष्प्रभावाः सर्वे जानन्ति एव। तदधिकृत्य या मन्ये मार्मिकभावाः अस्यां कवितायां सन्ति। काच कलित कुतुपात् किल मदिरां पीत्वा जनः प्रमाद्यति रे, को वा शृणुयात् देश विपत्तिं जनप्रतिनिधिः पश्यत रे। जनप्रतिनिधिः पश्यत रे। तत्र जनः प्रमाद्यति इति कविता वर्तते। वैश्विक घटनानाम् अपि उल्लेखाः अत्र सन्ति। भारतीयाः प्रधानमन्त्रिणः श्री लाल बहादुर शास्त्री वर्याः तास्कन्दे यद् जातं मन्ये सन्धिपत्रं तस्य उल्लेखः अत्र वर्तते। तास्कन्दे खलु राजनीतिनिपुणैर्वार्ता समारोपिता, कोशीजीनमुखैः प्रभावविपुलैः रण्यैर्महानेत्रिभिर्वार्ता सा कतिचित् दिनान्यसफला जाता अयूबेन वै। एवं प्रकारेण तत्र आतंकवादस्य अपि चर्चा, तस्य दुष्प्रभावाः अपि द्विवेदीवर्यैः वर्णिताः। धर्मः कलहस्य हेतुः न वर्तते इत्यपि तेषां मनसि आसीत्। अत्र सर्वेऽपि जीवा भगवत्स्वरूपा द्रव्यं परेषामथ लोष्टतुल्यं, न्याय्याच्च मार्गाच्च धनार्जनं वै, कुत्रास्ति धर्मः कलहस्य हेतुः। कुत्रास्ति धर्मः कलहस्य हेतुः। एवं प्रकारेण द्विवेदीवर्याः समाजं प्रबोधयति अपि, तत्र जनान् प्रबोधयति अपि। तत्र वैज्ञानिक्यः उन्नतयः तत्र प्रचलिताः सन्ति अस्माकं समाजे, किन्तु हृदये सन्तोषः नास्ति। तत्र द्विवेदीवर्याः प्रबोधयन्ति हृदि तोषो नानीतः। अत्र मन्ये मधुराः भावाः सन्ति। किं किं जातं वैज्ञानिक उपलब्धिभिः, किन्तु हृदये सन्तोषः नास्ति। एवं प्रकारेण यौजनलक्षात् सुधांशु बध्याद् ग्रावचयोप्यानीतः, अग्रे चापि जिगमिषुर्लोकान् हृदि तोषो नानीतः। नित्यनूतनैराविष्कारैः स्वर्गो भुव्यानीतः, किन्तु हृदि तोषो नानीतः। आचार्य द्विवेदीनां मन्ये सिद्धांत रूपेण वक्तव्यम् आसीत्। तत्र मन्ये स्वीकृतिः वा आसीत्, आचारहीनं न पुनन्ति वेदाः। चरित्रस्य पवित्रता नितराम् आवश्यकी वर्तते इति द्विवेदीवर्याः न केवलं भारतवर्षे अपितु सम्पूर्णे विश्वे चरितस्य पवित्रता भवेत् इति ते प्रबोधयन्ति। निजमानसं कुरु पावनं, कुरु चात्मचरितं पावनं, कुरु देशचरितं पावनं, कुरु विश्वचरितं पावनं। तत्र सम्पूर्णे विश्वे याः समस्याः सन्ति, तत्र मन्ये दुर्घटनाः सञ्जायन्ते, ताः अधिकृत्य अपि ते स्वकीये ग्रन्थे लिखन्ति। यथा दुर्भरशस्त्रभरैरवनम्रा क्रोशति धरणी दीना, लोकानामभिरामः प्राणाः कंपन्ते धृतिहीनाः। एवं प्रकारेण तत्र साहित्यमाध्यमेन अपि सदुपदेशेन अपि विश्वं सत्पथं तत्र नेतुं शक्यते इति तेषां मनसि विचारः आसीत्। अतः ते वदन्ति, अनेन विहिता रचनाः प्रणवकृता एव विश्वविख्याताः, नवा नवाः किल भावा यासु बहवः प्रकाश्यन्ते। एवं प्रकारेण तृतीयं खण्डं तत्र वर्तते अनुदित लघुकाव्यं। तत्र ये वैदेशिकाः कवयः, यथा इटली देशस्य कविः गियोवन्नी रेवोनी प्रभृति सन्ति बहवः कवयः। तेषां कवितानां संस्कृते पद्यानुवादः, ये मन्ये उपभाषाणां कविताः सन्ति, यथा रसिया गीतानि सन्ति। अकेली घेरी वन में आए, शाम तेने कैसी ठानी रे। अस्य सरसानुवादः द्विवेदीभिः विहितः।
एकाकिनीं श्याम वने कथं मां वृणात्सि मानिन् निबलां हि बालां वृन्दावनं यामि ततो निवृत्ता येष्यामि वर्षावनमेव भूयः। एवं प्रकारेण रसिया छन्दसामपि संस्कृते पद्यानुवादः द्विवेदिवर्यैः विहितः। तत्र चतुर्थ खण्डं वर्तते वैदिक सूक्त सौरभम्। अस्मिन् ये वैदिक सूक्तानि यानि वैदिक सूक्तानि सन्ति तेषां पद्यानुवादः अथवा संस्कृत रूपान्तरः पद्य रूपान्तरः द्विवेदिभिः विहितः। गुरुमुखात् वेद वेदांगानाम् अध्ययनं द्विवेदिवर्यैः कृतमासीत्। भवन्तः पश्यन्तु, पुरुषसूक्तं भवन्तः जानन्ति एव, ततः एकस्य मन्त्रस्य संस्कृत रूपान्तरं पश्यन्तु। ब्रह्माण्डमस्माच्च विराट् स्वरूपं ब्रह्मा ततो भूत् पुरुषः परो यः ससर्ज भूमिं च पुरश्च सर्वास् तासु प्रविष्टः स्वपुरीषु जीवः। अत्र मया अनुभूतं यद् वैदिक मंत्राणां भावावबोधाय सहायकाः सन्ति द्विवेदिवर्याणां एते अनुवादाः अथवा रूपान्तराणि। तत्र द्वितीयं तत्र रचनावल्यां ग्रन्थः वर्तते सप्तशती संग्रहः। अयम् अपरः ग्रन्थः सप्तशती संग्रहः एषः। अयमपि ग्रन्थः राष्ट्रीय संस्कृत संस्थानात् प्रकाशितः। अत्रापि तथैव सम्पादकाः पुनश्च पुरोवाक् लेखकाः। अत्र प्रथमः वर्तते सदुक्ति सप्तशती। महापुरुषाः ये भारते अभवन् अथवा कदाचित् विदेशे अपि तेषां विचाराः संकलिताः गीता प्रेस गोरखपुर द्वारा। आचार्य वर्यैः ततः संकलय्य सप्तशती इयं प्रकाशिता संस्कृत अनुवाद माध्यमेन। अत्र वाल्मीकि, व्यास, महावीर, बुद्ध, रामानुज, निम्बार्क, वल्लभाचार्य, मध्व, चैतन्य, ज्ञानेश्वर, नानक, कबीर, सूर, तुलसी, तुकाराम, रामदास, रामतीर्थ, रामकृष्ण परमहंस, विवेकानंद प्रभृतयः महापुरुषाः अस्मिन् भारते जाताः। विदेशेषु अपि तत्र श्री हनुमान प्रसाद पोद्दार महाभागैः संकलय्य संतवाणी इति नाम्ना संग्रहीताः गीता प्रेस्तः प्रकाशिताः। ततः षडधिक सप्तशतं पद्यानि द्विवेदिवर्यैः विरचय्य तत्र सदुक्ति सप्तशती नाम्ना प्रकाशितानि। अत्र भवन्तः पश्यन्तु, महत्संगं सदा कुर्यात् सुखार्थमिह बुद्धिमान् महावृक्षे खगाश्छायां लभन्तेथ फलानि च। अर्थात सदैव महतां संगः करणीयः। अविश्वासी चलो भीरुष चिंतावानिन्द्रियानुगः संशयात्मा कदाचित् किं स्वप्नेपि सुखवान् भवेत्। अत्र इदमपि द्रष्टव्यं यद्वेदी महाभागानां प्रवृत्तिः महापुरुषाणां आचरणे, महापुरुषाणां वचने, महापुरुषाणां उपदेशे च आसीत्। अन्यथा ते कथम् अत्र प्रवृत्ताः अभविष्यन्। द्वितीया या वर्तते सौन्दर्य सप्तशती। श्रृंगार रसस्य इयं प्रसिद्धा कृतिः वर्तते। बिहारी सत्सई इति नाम्ना हिंदी जगति सुविख्याता कृतिः वर्तते। तस्य संस्कृत पद्यानुवादः पूर्वं तावत् अत्र भूमिकायां द्विवेदिवर्यैः अत्र किञ्चित् लिखितमपि, किन्तु यदा वयं पश्यामः अनुवाद कर्मणि प्रवृत्ताः द्विवेदिवर्याः यद् मन्ये विवक्षा वर्तते मूललेखकस्य मूलकवेः, तत्र गत्वा तदवबोध्य पुनः काव्यकर्मणि प्रवृत्ताः भवन्ति। एषा विशेषता, एतद् वैशिष्ट्यं वर्तते द्विवेदिवर्यस्य।
कदाचित् कथाप्रसंगेषु गुरवः वदन्ति एवं क्रमेण गुरुभिः द्विवेदी महाभागैः उक्तं छन्दः सहजतया अवतरति, अन्यथा कृत्रिमता आयाति। छन्दः सहजतया अवतरति स्म द्विवेदीवर्यस्य, तस्मादेव तैः उक्तम्। अत्र उदाहरणमेकं पश्यन्तु। दुरतिन कुच विच कंचुकी चुपरी सारी सेत, कवि आँखन के अर्थ लौ प्रगति दिखाई देत। अत्र पद्यानुवादं पश्यन्तु। तत्र विशुभ्रशाट्यां नवचोलवस्त्रे स्थूलाबुरोजौ परिदीव्यतः स्म, कवि प्रयुक्तेषु यथा सुवर्णेष्वर्थः स्वयं प्रस्फुटितोऽस्ति काव्ये। अपि च तत्र अन्येपि ये मन्ये विशेषाः तत्र सन्ति काव्ये द्विवेदीवर्यस्य। पश्यन्तु। कनक कनक तय सो गुनी मादकता अधिकाय, उही खाए बहुरातु है इहि पाए बहुराई। द्विवेदीवर्यस्य अनुवादं पश्यन्तु। अत्र शब्दालङ्कारः अपि तथैव सुरक्षितः। उक्तं ध्रुवं शतगुणं कनकान्मदस्य, संवर्धनाय कनकं ह्यधिकं जगत्याम्, एकं नरस्तु मदवान् किल भक्षयित्वा, लब्ध्वैव चैकमपरं भवति प्रमत्तः। अत्र शब्दकोश ज्ञानं द्विवेदीवर्यस्य आसीत्। तस्य प्रभावेण शब्दालङ्कारस्य रक्षणम् अत्र जातम्। अपरः वर्तते तुलसी सूरकाव्यसंग्रहः। तृतीयः वर्तते तुलसीसूर काव्यसंग्रहः एषः। अयं ग्रन्थः अपि राष्ट्रीय संस्कृत संस्थानतः एव प्रकाशितः। अत्र गोस्वामी तुलसीदासस्य, महाकवेः भक्तकवेः सूरदासस्य च अत्र कविताः काव्यानि संस्कृत पद्यानुवादरूपेण प्रकाशितानि सन्ति। क्वचित्तु मूलकाव्ये लयगतिः या वर्तते सा अत्रापि मन्ये द्रष्टुं शक्यते। इदं वैशिष्ट्यं वर्तते। वस्तुतः द्विवेदीवर्यस्य उद्देश्यम् आसीत् लोके प्रसारः भवेत्। तस्मात् पाण्डित्यप्रदर्शनं तैः कुत्रापि न कृतं। तत्र पाण्डित्यप्रदर्शनं तत्र न दृश्यते। तो प्रथमे खण्डे तुलसी काव्यसंग्रहे तत्र गोस्वामी तुलसीदासस्य विनयपत्रिका, कवितावलिः, श्लोकावलिः, श्री जानकी मंगलम, श्री पार्वती मंगलम, वैराग्य संदीपनी, वरवै रामायण, श्रीमद् हनुमद्बाहुकम एवं प्रकारेण एतानि काव्यानि संस्कृत पद्यानुवाद रूपेण प्रकाशितानि। अत्र उदाहरणम् एकं पश्यन्तु। राम बाम दिशि जानकी, लखन दाहिनी ओर, ध्यान सकल कल्याणमय, तुलसी सुर तरु तोर। पश्यन्तु। श्री जानकी यस्य विभाति वामतः, श्रीलक्ष्मणो दक्षिणतश्च राजते, ध्यातश्च यो मंगलमोद शान्तिदः, स एव रामस्तुलसी सुरद्रुमः। एवं प्रकारेण यदि कश्चन किंचित संस्कृत ज्ञानं रक्षति चेत अत्र संस्कृतं ज्ञातुं शक्नोति। पुनपि तत्र बहवः तत्र सन्ति। द्वितीय खण्डे सूरकाव्यसंग्रहे तत्र सूरदासस्य सूररामचरितावलिः, सूरविनयपत्रिका च विद्येते। तत्र एकम् उदाहरणम् अत्र प्रस्तौमि। प्रसिद्धं यद् वर्तते, प्रभु मोरे अवगुण चितन धरो, समदर्शी है नाम तिहारो, चाहो तो पार करो, एक लोहा पूजा में राखत, एक घर बधिक परो, पारस गुण अवगुण नहीं चितवत, कंचन करत करो। अनुवादं पश्यन्तु भवन्तः।
चित्ते कदाप्यवगुणान्न निधेहि मे त्वं ख्यातो यथासि समदृक् च तथा विधेहि पूजास्थले प्रणिहितं खलु लोहमेकं दृष्टं जनैर्बधिकगेहगतं तथान्यत् न स्पर्शरत्नमिह नाथ करोति भेदं स्वर्णं करोति सकलं सममेव सद्यः। एवं प्रकारेण अत्र सरसानुवादः सत्कविभिः द्विवेदी महाभागैः कृतः। अनन्तरम् अन्तिमः भागः वर्तते रचनावल्याः विविधकाव्यसङ्ग्रहः। अयं ग्रन्थः तत एव प्रकाशितः इदानीं केन्द्रीय संस्कृत विश्वविद्यालय इति नाम वर्तते, ततः प्रकाशितः। अत्र 4 खण्डानि सन्ति। द्विवेदी महाभागानां ये अनुवादाः सन्ति तत्र मुख्यतया मूलकाव्यस्य रसास्वादः कर्तुं शक्यते इति वैशिष्ट्यं प्रायः ये अनुशीलनपराः द्विवेदीवर्याणां काव्यानां तैः अनुभूयते। यथा अस्मिन् खण्डे तत्र 4 भागाः सन्ति। तत्र भारतीयानां विदेशिकानां च कवीनां काव्यानां संस्कृतपद्यानुवादाः प्रकाशिताः। तत्र अनुवादस्य मन्ये समधिकं स्वरूपं वर्तते द्विवेदीवर्यस्य रचनाधर्मितायां। मौलिक्यः रचनाः न्यूनाः, तदपेक्षया अनुवादाः समधिकाः सन्ति। पुनः अनुवादाय यानि काव्यानि चितानि तैः द्विवेदीवर्यस्य साहित्यिकरुचिः अपि प्रकटिता भवति। तत्र कदाचित् मूलकाव्ये लयः गतिः वा या वर्तते तदनुसृत्य एव अपि द्विवेदीवर्याणाम् अनुवादाः उच्चारयितुं शक्यन्ते। तत्र कदाचित् एवमपि वक्तुं शक्नुवन्ति ये आलोचकाः समीक्षकाः यत् कदाचित् मूलादपि समधिकं सरसम् अनुवादं कुर्वन्ति पंडित प्रेमनारायण द्विवेदी महोदयाः। तत्र ते सहृदयाः अपि कवयः अपि, तस्मात् एतत् वैशिष्ट्यम् आयाति। अस्मिन् चतुर्थे अस्मिन् खण्डे प्रथमं खण्डं वर्तते रहीम काव्य सुषमा। अत्र रहीम सोरठा, रहीम श्रृंगार सोरठा एवं तत्र बहूनि काव्यानि सन्ति। प्रसिद्धम् एकम् उदाहरणम् अत्र प्रस्तौमि। कहू रहीम कैसे बने केर बेर को संग, वे रस डोलत आपने इनके फाटत अंग। तत्र अनुवादं पश्यन्तु, तदनुसृत्येव प्रचलति। कदली बदरी संगः कथं क्षेमाय कल्पते, दोलायते रसे नैका विदीर्णांगी तथा परा। अत्र मूलम् अपि अतिशेते कदाचित् अनुवादोऽयम्। द्वितीयं खण्डं वर्तते अश्रुकाव्यं। प्रसिद्धम् इदं काव्यं हिंदी जगति। जयशंकर प्रसादस्य आंसू इति काव्यस्य सरलं सरसं पद्यानुवादं द्विवेदीवर्यः कृतवान्। या घनीभूता पीडा मनसि तस्य काव्यमाध्यमेन प्रकटीकरणं वर्तते इदं काव्यं। तत्र पश्यन्तु, प्रथमम् एव पद्यं। जो घनीभूत पीड़ा थी मस्तक में स्मृति सी छाई, दुर्दिन में आंसू बनकर वह आज बरसने आई। अनुवादं पश्यन्तु। सा मे पीड़ा घनीभूता मस्तके स्मृतिवत् स्थिता, दुर्दिने बाष्पधारे वाधुना वर्षितुमागता। एवं प्रकारेण तृतीयं खण्डं वर्तते स्फुटकाव्यानि। तत्र बहवः कवयः सन्ति। तत्र वैदेशिकाः अपि आगस्टाइन, एमर्सन, कन्फ्यूशियस, भारतीयाः अपि ते रसखान, आनंदघन, रविदास, जगन्नाथ, कबीर, बुद्ध, सुकरात एवं पद्माकरः
कविः हिंदी जगति प्रसिद्धः कविः सोऽपि कविः अस्माकं सागरनगरस्य निवासी आसीत् इति मन्ये अस्माकमपि गौरवाय अपि च अस्माकं मानाय वर्तते। तस्यापि पद्माकरस्य पद्यानुवादं कृतवान् आचार्य कविः प्रेमनारायण द्विवेदी। तत्र मन्ये बहुनि पद्यानि सन्ति, तथापि निंदक नियरे राखिए आंगन कुटी छवाय, बिन पानी साबुन बिना निर्मल करे सुभाय। अनुवादं पश्यन्तु। समीपं निंदकं रक्ष कारयित्वांगणे कुटीं, विना तोयं विना फेनं स्वभावं क्षालयत्यसौ। अत्र अनुवादेषु या सरसता वर्तते, सहजता वर्तते, पुनश्च मूलपाठस्य या अनुगामिता वर्तते, सा नितरां श्लाघनीया। अनन्तरं चतुर्थखण्डं वर्तते गद्यम्। अत्र 7 आलेखाः सन्ति द्विवेदीवर्याणां। ते समीक्षकाः अपि आसन् इति अत्र ज्ञातुं शक्यते। कारणम् अत्र शोधपराः निबन्धाः अत्र सन्ति। रामायणं तेषां प्रियं काव्यम् आसीत् इति ते वारं वारं कथयन्ति स्म। ते लिखन्ति अपि, काव्यमिदं गभीरं समग्र काव्यगुणसम्पन्नम् अतिमधुरं च वर्तते। रामायणम् अर्थात रामायणं समग्र काव्यगुणसम्पन्नम् अतिमधुरं च वर्तते, गभीरं वर्तते इति तेषां मनसि विचारः आसीत्। श्रीमद् हनुमद् बाहुकम् एषः ग्रन्थः अपि गोस्वामी तुलसीदासवर्यस्य। वस्तुतः द्विवेदीवर्याणां एषा इच्छा आसीत् यद् स्तोत्रकाव्यानि जनैः सहजतया प्राप्तव्यानि भवेयुः इति। अतः तैः उक्तं यद् स्तुतयः तत्र फोटोकॉपी कृत्वा अथवा लघुपुस्तिकारूपेण प्रकाश्य तत्र जनेभ्यः समर्पिताः स्युः। अनेन ये सामान्यजनाः ते अपि ज्ञातुं शक्नुवन्ति कीदृशं भवति स्तोत्रम्, अथ च तेषां पाठेन तेषां रोगाः, तेषां व्याधयः दूरी भविष्यन्ति। एवं प्रकारेण सहृदयतया ते बहुवारम् उक्तवन्तः। तदनुसृत्य एतत् प्रकाशितं वर्तते श्रीमद् हनुमद् बाहुकम्। अत्र मूलपाठः अपि वर्तते, हिंदी भावार्थः अपि वर्तते, पुनश्च संस्कृतपद्यानुवादः अपि वर्तते। अनेन अयं ग्रन्थः नितरां उपयोगी सञ्जातः श्रीमद् हनुमद् बाहुकम् इति। कारणम् अत्र जनाः सहजतया हिंदी भाषायाः भावार्थं ज्ञातुं शक्नुवन्ति। ये जानन्ति उपभाषां ते मूलपाठं तुलसीदासस्य, अपि च संस्कृतपद्यानुवादमपि, अर्थात सहैव ते अवधि उपभाषां, हिंदी भाषां, संस्कृत भाषां च पठितुं शक्नुवन्ति। एवं प्रकारेण अत्र उदाहरणम् अपि वर्तते। मन्ये समयः अतिक्रामति। पद्यकादम्बरी इति एका विशिष्टा रचना वर्तते। मान्यः महाकविः बाणभट्टः सुप्रसिद्धः गद्यकारः, बाणस्तु पंचाननः इति ख्यातः। तस्य कादम्बरी विशिष्टा काचित् रचना। ये सामान्य जनाः ते कादम्बरी पठने महत् काठिन्यम् अनुभवन्ति, किन्तु कविवराः सत्कवयः द्विवेदी महाभागाः कादम्बरीम् अवगम्य पुनः तस्य सरसं पद्यरूपान्तरं कृतवन्तः। अत्र इदम् अवधेयं यद् देववाणी परिषद दिल्लीतः प्रकाशितं 19+200 वर्षे, अर्थात 3 वर्षपूर्वमेव। तत्र ग्रन्थारम्भे एव द्विवेदीवर्याः लिखन्ति, प्रणम्य वाणीं मनसा प्रवीणां
मनः स्थितां वादयतीं च वीणां बाणेन भावैर्ललितैः प्रवृद्धां कादम्बरीं तां रचयामि पद्यैः। अर्थात ते कादम्बरीं पद्यैः रचयन्ति इति। अत्र यथा एकं पद्यं श्रावयामि। आसीत् पृथिव्यां प्रथितो नरेन्द्रैः समर्चिताज्योऽन्यमहेन्द्रतुल्यः चतुः समुद्रान्तसुमेखलायाः भर्ता भुवः शूद्रकनामधेयः। अत्र पाठभेदाः अपि सन्ति। यथा द्वितीये चरणे समर्चिताज्योऽन्यमहेन्द्रतुल्यः, अत्र पाठभेदः अपि स्वयं द्विवेदीवर्यैः तत्र हस्तलिखिते प्रपत्रे विद्यते। तत्र बहवः पाठभेदाः सन्ति। अत्र शोधविषये अहं वदिष्यामि। समर्चिताज्योऽन्यमहेन्द्रतुल्यः, अत्र समर्चितः स इवापरेन्द्रः, इदमपि अत्र ज्ञातुं शक्यते यत् पाठभेदः अयं भवितुम् अर्हति। अप्रकाशितमपि साहित्यं किञ्चित् इदानीमपि वर्तते। यद् मया श्रुतं यद् ज्ञातं तदनुसृत्य श्री हनुमत् गद्यकाव्यं विवाहपद्धतिः काचित् रचना वर्तते। इदानीमपि मन्ये तेषां वंशजानां पार्श्वे स्युः। तेषां पौत्रः श्री सूर्यकान्त द्विवेदी पद्यकादम्बरीं तत्र हस्तलिखितेषु पत्रेषु अन्विष्य प्रकाशितां कारितवान्। अनन्तरं केचन श्लोकाः द्विवेदीवर्यैः लिखिताः। यथा विद्यार्थिनः प्रायः गच्छन्ति तत्र प्रतियोगितासु, श्लोक पाठ प्रतियोगितासु अथवा अन्त्याक्षरी प्रतियोगितासु, तत्र पंचमाक्षर वर्णैः प्रायः श्लोकाः न मिलन्ति। द्विवेदीवर्यैः तत्र विरचय्य तत्र प्रदत्ताः शक्तिमिश्रेभ्यः, शक्तिमिश्रः अत्र संस्कृतशिक्षकः इदानीं वर्तते, स श्लोकान् इमान् मह्यं दत्तवान्। णकारो मध्यभागे च प्रणवस्य विराजते प्रणवात् जगदुत्पन्नं विभ्राजति नवं नवम्। एवं प्रकारेण णकारेण ये श्लोकाः प्रारब्धाः ते अत्र प्रदत्ताः। द्विवेदीवर्यैः PhD इति उपाधिः अपि सम्प्राप्तः अस्माकं सागर विश्वविद्यालयात् 64-19 क्रैष्टाब्दे। वैष्णवपुराणेषु आचारसमीक्षा एतद् अपि पुस्तकरूपेण प्रकाशितं। तत्र 88-18-2000 वर्षे, अर्थात किंचित् कालपूर्वमेव। अत्र द्विवेदीवर्यस्य जीवनपरिचयः, तत्र आचार समालोचना, तत्र परिभाषा, तृतीय अध्याये सदाचार प्रेरकतत्त्वानि, आचारस्य मूलतत्त्वानि, तत्र दशकं धर्मलक्षणमिति, वर्णानाम् आचाराः, कर्तव्याकर्तव्य विवेचनं, शिष्टाचार निरूपणं, तत्र वर्णाश्रम कर्तव्यानि, ब्रह्मचर्य आश्रमान्तर्गतं आचरणानि। मन्ये ये जनाः शास्त्रीय पद्धत्या जीवितुम् इच्छन्ति, आचरणं कर्तुम् इच्छन्ति, तैः इदं पुस्तकम् अवधेयम्, अवश्यरूपेण अवधेयम्। अत्र मन्ये विशालोऽयं ग्रन्थः प्रकाशितः सत्यं पब्लिकेशन्तः। हिंदी भाषायामपि द्विवेदीवर्यैः विरचिताः ग्रन्थाः केचन सन्ति। यथा शनि चालीसा, अत्र मम पार्श्वे वर्तते शनि चालीसा इति हिंदी भाषायाम्। अत्र शनि चालीसा तेषां मनसि आसीत् जनाः पीडिताः भवन्ति शनि अथवा अन्ये ये क्रूरग्रहाः सन्ति तेषां प्रकोपात्, तेषां रक्षणाय एतादृक् कार्यं कर्तव्यम् इति तेषां मनसि आसीत्।
अपना सागर ताल बचाओ। एवं प्रकारेण अत्र अस्माकं सागरे एकः विशालः तडागः वर्तते। पूर्वं तावत् द्विवेदीवर्याणां समये तस्य जलं पेयम् आसीत्, किन्तु कालाय तस्मै नमः इदानीं जलं पेयं नास्ति, किं वक्तव्यं, जलमपि तत्र न्यूनमेव अस्ति। अस्तु, तर्हि अस्य सङ्गीतमयं गायनं भवितुम् अर्हति इति तत्र लिखितं वर्तते। द्विवेदीवर्यस्य मान्यताः काचन सन्ति, यथा छन्दः स्वयमेव अवतरति। तत्र कविना मन्ये प्रयासः न करणीयः भवति, छन्दः अवतरति इति तेषां धारणा आसीत्। रामायणं काव्यस्य आदर्शरूपम् अस्ति, कविभिः सहृदयैश्च तदवश्यं परिशीलनीयम् इति तेषां उपदेशः शिष्येभ्यः आसीत्। शास्त्रीयपरम्पराणाम् अध्ययनेन, भारतीयपरम्परायाः संस्काराणां आचरणेन द्विवेदीवर्याः नगरे मन्ये सज्जनरूपेण, सत्पुरुषरूपेण प्रतिष्ठिताः आसन्। बड़े महाराज इति अर्थात सम्मान रूपेण बहु सम्मानिताः ते नगरे आसन् इति मया बहुशः श्रुतम्। आचार्य राधावल्लभ त्रिपाठिना संस्कृत साहित्यस्य समग्र इतिहासे तेषां प्रशंसा विहिता वर्तते। चतुर्थे भागे तेषां साहित्येन अनुवादस्य विस्तृत भूमिका निर्मिता जाता। तेषां शोधग्रन्थः आचाराणां शास्त्रीय मार्गं उपदिशति। तेषां काव्यस्य यद् मानदण्डं तद् उत्कृष्टं वर्तते। एवं प्रकारेण तेषां प्रशस्तयः अपि काचन सन्ति। राधावल्लभ त्रिपाठी द्विवेदीवर्यं प्रयोगशील मौन साधकः इति वदति। वागीश शास्त्री पद्मश्री पुरस्कृतः अस्माकं नगरे समागतः, पूर्वं तातु दिवंगतः। पंडित प्रेमनाथ द्विवेदी अहंकार विनिर्मुक्तः विनम्र स्वभावशीलः सज्जनः आसीत् इति तेषां टिप्पणी आसीत्। रहस बिहारी द्विवेदी वर्यैः तु द्विवेदीवर्याणां प्रशस्तौ श्रद्धांजलिः एवं क्रमेण अत्र पद्यानि लिखितानि वर्तन्ते। श्री द्विवेदी कविः प्रेम नारायणः संस्कृते साधु काव्यानुवादे परः, न्यायशास्त्रे तथा काव्य सत्सर्जने राष्ट्रपत्यादृतो नेकधा मानितः। एवं प्रकारेण एषा प्रशस्तिः अत्र वर्तते। अनुवाद क्रमे अस्माकं आचार्य राधावल्लभ त्रिपाठी महोदयैः तेषां अनुवादशास्त्रम् इति ग्रन्थे या टिप्पणी विहिता तद् अवश्यम् अत्र मन्ये अवधेयम्। संस्कृतभाषायास्तु अनुवादैर्बहूपकृतम् अवलोक्यन्तां प्रेमनारायणस्य द्विवेदिनो अनुवादाः। तत्र कथं अहमिकया नवीना पदावली, नवीना आभाणका प्रौढोक्तयो वा तस्यानुवादैः समवतरन्ति। दिङ्मात्रम् उदाह्रियते तस्य बिहारी कवेः दोहाद्वयस्य संस्कृतानुवादो। मयि ब्रुवाणे नहि सा ब्रवीति, स्नेहे कृते कुप्यति दृष्टिपाते, विलज्जमाना हसतीव मुग्धा, गेहे जने सत्यपि नेत्रवार्ता। अत्र नयनन सो करें बात इत्यस्य अभिव्यक्तेः कृते नेत्रवार्ता इति पदं प्रायोजि कुशलेन अनुवादकेन। एतत् पदं संस्कृते नवीनं वर्तते। एवं अन्यदपि तत्र वर्तते। अत्र गवेषणा संभावनाः मन्ये बहव्यः अत्र वर्तन्ते। अत्र इदम् अवधेयं यद् शोधकार्यम् इदानीं किञ्चित् एव जातं। कारणं द्विवेदीवर्याणां साहित्यं प्रकाशितं नासीत्, इदानीं प्रकाशितं जातं, इदानीं किञ्चित् अप्रकाशितं। तस्मात् सामान्यजनस्य
मन्ये पार्श्वे एतत् साहित्यं नासीत्। तस्मात् डॉक्टर ऋषभ भारद्वाज वर्येण प्रथमं तावत् शोधकार्यं कृतं द्विवेदीवर्यम् अधिकृत्य। तत्र वर्णनात्मकम् अथवा परिचयात्मकं शोधकार्यम् आसीत्। संस्कृत के अर्वाचीन साहित्य के विकास में पंडित प्रेम नारायण द्विवेदी का योगदान इति विषयम् अधिकृत्य। तत्र केवलं परिचयात्मकः तत्र ग्रन्थः अस्ति। सामान्यतया किंचित किंचित तत्र विवेचनं वर्तते, किन्तु मन्ये तेन ग्रन्थेन द्विवेदीवर्याणां यत् कार्यं वर्तते तत् समाजस्य पुरतः समागतः। अनन्तरं संस्कृत विश्वविद्यालयात् उज्जयिनीतः सौंदर्य सप्तशती का काव्यशास्त्रीय अध्ययन एवं प्रकारेण खुशबू ठाकुर इति छात्रया शोधकार्यं विहितम्। केन्द्रीय संस्कृत विश्वविद्यालयस्य भोपाल परिसरतः स्तुतिकुसुममालायाः समीक्षात्मकम् अध्ययनम् इति शोधकार्यं पूजा यादव वर्यया कृतम्। एवं प्रकारेण केवलं 3 शोधकार्याणि अत्र। कदाचित् मम मित्रमणिना डॉक्टर ज्ञानरंजन पंडा महाभागेन उक्तं तिरुपतौ अपि एकं शोधकार्यं प्रचलितम् आसीत् जातं वा स्यात्, किन्तु इदानीं यत् कर्तव्यं तद् बहु वर्तते। यथा पंडित द्विवेदीवर्यस्य यद् शास्त्रीय ज्ञानं वर्तते, एकम् एकं शास्त्रम् उद्धृत्य एकम् एकं शास्त्रम् अवलम्ब्य शोधकार्यं भवितुम् अर्हति। यथा द्विवेदीवर्यस्य कोशज्ञानं, तत्र यथा इदानीं मया उद्धृतं राधावल्लभ त्रिपाठिनः उद्धरणं, तैः उक्तं नवीनं शब्दं तत्र प्रयुनक्ति द्विवेदीवर्याः। अतः कोशज्ञानं, छन्दोज्ञानं, तत्र वेदांगानि सन्ति तो वेदांगज्ञानं, तत्र 64 कलाः सन्ति, कलानां ज्ञानं तेषां, काव्यशास्त्रस्य ज्ञानं, तत्र अलङ्काराणां प्रयोगः वर्तते। अलङ्कार शास्त्रम् अधिकृत्य अथवा अलङ्कारान् अधिकृत्य शोधकार्यं भवितुम् अर्हति। तत्र विषयवस्तु अधिकृत्य, तत्र पात्र विवेचनम् अधिकृत्य, रस विवेचनम् अधिकृत्य, अनुवाद वैशिष्ट्यम् अधिकृत्य, यथा अनुवाद शास्त्रं राधावल्लभ त्रिपाठिभिः विरचितं, तत्र बहूनि उदाहरणानि सन्ति द्विवेदीवर्याणां, बहूनि उदाहरणानि। मन्ये सर्वाधिकं यद् प्रयुक्तं तत् सर्वं साहित्यं द्विवेदीवर्याणां वर्तते अनुवादशास्त्रे राधावल्लभ त्रिपाठिवर्यस्य उदाहरण रूपेण यत् प्रयुक्तं। तो द्विवेदीवर्याणां यद् भक्तकवीनाम् अनुवादाः ते पृथक्तया शोधकार्ये ग्रहीतुं शक्याः। पुनश्च समीक्षाः अपि, पद्यकादम्बरी, तत्र वैदिक सूक्तानां रूपान्तरं वर्तते। अतः रूपान्तर साहित्यम् अधिकृत्यपि, यतोहि कादम्बरी अपि संस्कृते वर्तते, द्विवेदीवर्यैः अपि संस्कृते एव पद्यरूपान्तरं कृतम्। अतः तथैव वैदिक सूक्तानां संस्कृत पद्यरूपान्तरं पृथक् विषयः भवितुम् अर्हति एषः। पुनः अत्र शास्त्रीय पाण्डित्यं, तत्र वेदानां ज्ञानं, यतोहि द्विवेदीवर्याः पौरोहित्यकर्म अपि कुर्वन्ति स्म। कदाचित् नगरे तादृशाः जनाः सन्ति ये मरणात् पूर्वं तत्र कामनां प्रकटितवन्तः, अस्माकं यद् मन्ये अन्तिमं यत् कार्यं भवति, दाह संस्कारः यद् भवति, अन्तिम संस्कारः, तत् द्विवेदीवर्यैः सम्पादितः स्यात् इति। एवं प्रकारेण बहवः जनाः अत्र सन्ति। तत्र वैदिक साहित्यस्य अनुशीलनं, रामायणस्य प्रभावः विशेषतया वर्तते द्विवेदीवर्यस्य साहित्ये। अतः रामायणं द्विवेदीवर्यस्य साहित्यम् अधिकृत्य तुलनात्मकं किञ्चित् अध्ययनं भवितुम् अर्हति। पुनश्च तत्र सामाजिकाः ये विषयाः सन्ति
तस्य पृथक्तया अध्ययनं भवितुम् अर्हति। प्रासंगिकताया वर्तते सा निरूपिता भवितुम् अर्हति। द्विवेदीवर्याः तु मन्ये सेतुरूपेण कार्यं कृतवन्तः। यथा सेतुः भवति प्रायः तटद्वयं योजयति, तथैव द्विवेदीवर्यैः भाषाः संयोजिताः सेतुमाध्यमेन, अनुवादमाध्यमेन। अत्र ये काव्यशास्त्रीयाः सम्प्रदायाः सन्ति, एकम् एकं सम्प्रदायम् अधिकृत्य अथवा अलङ्कारं, गुणम् अथवा ध्वनिं, वक्रोक्तिं वा रीतिं वा अनुसृत्य शोधकार्यं भवितुम् अर्हति। पुनः वैश्विकता वर्तते द्विवेदीवर्यस्य साहित्ये। यद् मौलिक साहित्यं वर्तते तत्र ग्लोबलाइजेशन तत्र द्रष्टुं शक्यते, किन्तु ग्लोबलाइजेशन इति काचित् वाणिज्यिक अवधारणा वर्तते। वसुधैव कुटुम्बकम् इति वक्तुं शक्यते, तत्र वर्तते। पुनश्च सामाजिक हिताः तत्र सन्निहिताः सन्ति। द्विवेदीवर्ये पूर्ववर्तीनां कवीनां यः प्रभावः वर्तते तदपि अवलोकयितुं शक्यते। द्विवेदीवर्यस्य पुस्तकालयः वर्तते, नैजः पुस्तकालयः। तत्र उपयोगिन्यः टीकाः तत्र सन्ति ग्रन्थानां, संस्कृतटीकाः प्राचीनाः, हस्तलिखिताः अपि ग्रन्थाः सन्ति। इदानीमपि यद् अप्रकाशितं साहित्यं वर्तते तदधिकृत्य अपि कार्यं कर्तुं शक्यते। पुनः द्विवेदीवर्याणां गद्यं यद् वर्तते अर्थात् विधादृष्ट्या अपि कार्यं कर्तुं शक्यते। एवं प्रकारेण द्विवेदीवर्याणां यत् साहित्यं वर्तते तत्र महत् कार्यम् इदानीमपि अवशिष्टं वर्तते। तेषां यदि वयं साहित्यं पश्यामः चेत् तत्र इदानीं यावत् यत् प्रकाशितं तद् वर्तते 3,200 मितानि पृष्ठानि। इदानीं यावत् यत् प्रकाशितं वर्तते तत्रापि पद्यकादम्बरी मया न योजिता, तत्र हिंदी कविताः न संयोजिताः। तत्र कविवरम् अधिकृत्य शोधकार्याणि किञ्चित् जातानि, इदानीं संहिताः मया। अतः बहु कार्यं करणीयं द्विवेदीवर्याणां सत्साहित्यम् अधिकृत्य। मया तु एवं वक्तुं शक्यते यद् अयम् अवसरः मह्यं कल्पितः। ये आयोजकाः सन्ति ते प्रणम्याः। अहं हृदयेन तान् प्रति कृतज्ञः अस्मि। ते तु मह्यम् अवसरं प्रदत्तवन्तः येन द्विवेदीवर्याणां सत्साहित्यम् अत्र मया उपस्थापितं। वस्तुतः वक्तुं शक्यते पंडितः प्रेमनारायणः सत्कविः, पंडितः प्रेमनारायणः सत्कविः। अस्तु, अत्र ये श्रोतारः सन्ति तेभ्यः अपि मम प्रणामाः। अत्र ये सभापतयः आचार्याः प्रोफेसर हरेकृष्ण शतपथी महाभागाः, सुकवयः सहृदयाः आचार्याः प्रमोदचंद्र मिश्र महाभागाः, पुनश्च अत्र आचार्य प्रशांत कुमार महला महाभागाः, ये सुकवयः, ये सहृदयाः, योजकस्तु सुदुर्लभः, एवं प्रकारेण संयोजकाः प्रोफेसर बुद्धेश्वर षडंगी महाभागाः। तैः वार्ता जाता मया प्रथमं तावत् अस्मिन् एव क्रमे अस्य कार्यक्रमस्य विषये वार्तया एव अहं नितरां सन्तुष्टः। इदानीं अवसरः अतः अत्र एतत् कथयितुं मन्ये पारयामि यद् नितरां प्रणम्याः बुद्धेश्वर षडंगी महाभागाः, मम अग्रजाः, मम मन्ये प्रणयिनः आचार्याः पूर्णचन्द्रोपाध्याय महाभागाः, तेषां कृपामयी भवति एव। इदानीं पुनरपि अस्माकं ये सत्कवयः पंडित प्रेमनारायण द्विवेदी वर्याः, तान् वारं वारं प्रणम्य विरमामि विस्तरात्। इदानीं समयः अपि अतिक्रान्तः, तत्कृते क्षन्तव्योऽयं जनः। अस्तु, वारं वारं प्रणामाः, वारं वारं प्रणामाः। नमांसि। बहुशोभनम्, अत्यन्तं सुन्दरम्।
सर्वेषां कृते तु उपयोगी वर्तते। प्रशान्त हा अग्रे सार। तर्हि नौनिहाल गौतम महोदयानां कृते व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। ते अद्य सम्यक्तया प्रेमनारायण द्विवेदिनः काव्येषु गवेषणाधारा इति विषयम् अत्र उपस्थापितवन्तः। आलोचना प्रसंगे कवीनां परिचयः, सागरनगरे तेषां कथम् अवस्थितिः अस्मिन् विषये ते आलोचितवन्तः। अपि च तेषां परिचय प्रसंगे तेषां बहवः गुरवः आसन्, यथा वेदगुरु भयालाल, व्याकरण गुरु गोविंदाचार्य रघुनाथ शर्माणः, न्यायगुरु देवानंद, नव्यन्याय लक्ष्मीनारायणादि गुरु विषये ते सम्यक् आलोचितवन्तः। शिक्षा विषये अपि कवीनां शिक्षा विषये अपि ते सम्यक् उपस्थापितवन्तः। अनुवाद कलायां धुरीणः आसन् प्रेमनारायण द्विवेदिनः। हिंदी आंग्ल भाषया बहु अनुवाद कार्यं ते कृतवन्तः। कारगिल विषयम् अधिकृत्य अपि ते कवितां रचितवन्तः। तत्र ते केवलं न कवयः आसन्, अपि तु अशी चालनायां मल्ल विद्यायाम् अपि ते सिद्धहस्ताः आसन्। गोसेविनः अपि ते आसन् अस्माकं कवयः। अध्ययन व्यसनिनः आसन् इति अस्माकं आलोचकाः अत्र उपस्थापितवन्तः। 2005 ख्रीष्टाब्दे राष्ट्रपति सम्मानेन ते सम्मानिताः अभवन्। साहित्य अकादेमी दिल्ली पक्षतः ते प्राप्तवन्तः रामचरितमानसार्थं। साहित्य अकादेमी दिल्ली पक्षतः सम्मानेन ते अपि सम्मानिताः आसन्। 2006 ख्रीष्टाब्दे ते दिवंगताः। तेषां ग्रंथ परिचय विषये सम्यक् आलोचितवन्तः। प्रकाशितेषु काव्येषु श्रीमद् रामचरितमानसं संस्कृतानुवादः कविना कृतः। 1977 मध्ये अनुवादः संजातः, परन्तु 2005 ख्रीष्टाब्दे प्रकाशनम् अभवत्। तत्र 17,000 पद्यानि तत्र सन्ति। तत्र बहुभिः छन्दैः यथा श्रद्धरा, मालिनी, भुजंगप्रयात, मंदाक्रांता छन्दांसि प्रयुक्तानि तत्र सन्ति अनुवादकार्ये। भावाभिव्यक्तेः तत्र प्राधान्यं वर्तते तेषाम् अनुवादकार्ये। राष्ट्रीय संस्कृत संस्थान पक्षतः प्रकाशितः काव्यसंग्रहः भवति तेषां ग्रन्थः। तत्र 4 खण्डानि सन्ति। तत्र स्तुतिकुसुममालाः, विभिन्नानां देवानां स्तुतिः अत्र वर्तते। अनन्तरं द्वितीयं खण्डं वर्तते स्फोटकाव्यम्। अत्र 84 रचनाः सन्ति। सामाजिकानां मार्गदर्शनम् अत्र विद्यते। मदिरापानस्य निन्दा, आतङ्कवादस्य दुष्प्रभावः, अपि च तास्कन्द संधि पत्र विषये अत्र अपि आलोचनं वर्तते। यथा तत्र महोदयैः उदाहरणं प्रदत्तं, निजचरितं कुरुपावनं, विश्वचरितं कुरुपावनम्, एवं प्रकारेण कविना तत्र चरित्र उन्नयनार्थं सामाजिकानां कृते उपदेशः प्रदत्तः कविना। पुनश्च अनुदित लघुकाव्यम्, अत्र वैदेशिक कवीनां कवितानाम् अनुवादः अत्र विद्यते। पुनश्च चतुर्थे खण्डे वैदिक सूक्त सौरभम्, चतुर्थ खण्डं भवति वैदिक सूक्त सौरभम्। अत्र वैदिक सूक्तानां संस्कृतानुवादः विद्यते। पुरुष सूक्तस्य अनुवादः कथम् अत्र संस्कृतेन सहज सरल भाषया कविना कृतः, अस्मिन् प्रसंगे अस्माकम् आचार्यः अत्र उदाहरणं प्रदत्तम्। पुनश्च सप्तशती संग्रह, अत्र राष्ट्रीय संस्कृत संस्थान पक्षतः प्रकाशितोऽयं ग्रन्थः। पुनश्च सदुक्ति सप्तशती, तत्र महापुरुषाणां जीवनदर्शनम् अत्र संकलितम् अस्ति। पुनश्च सौन्दर्य सप्तशती, यद्यपि हिंदी भाषया वर्तते तथापि अत्र अस्यां संस्कृतानुवाद कविना कृतः। तुलसी सुर काव्य संग्रह, संस्कृत राष्ट्रीय संस्कृत संस्थान पक्षतः अपि अयं ग्रन्थः प्रकाशितः। विविध काव्य संग्रह, यथा केन्द्रीय संस्कृत विश्वविद्यालय पक्षतः अयं ग्रन्थः प्रकाशितः वर्तते। अत्र 4 खण्डानि सन्ति। तत्र
भारतीयानां वैदिकानां कवीनां कवितानुवाद अत्र वर्तते। तत्र रहीम काव्य सुषमा अत्र वर्तते। पुनश्च अपरम एकम काव्यम वर्तते अश्रु काव्यम, हिंदी भाषया वर्तते आशु इति यत् काव्यम, तस्य संस्कृतानुवादः कविना कृतः। पुनश्च स्फोट काव्यानि वैदिक कवीनां कविता वैदेशिक कवीनां कवितानाम् अत्र संस्कृतानुवादः वर्तते। अपरम काव्यम पद्यम, सप्त आलेख्याः अत्र सन्ति। अपरम एकम काव्यम भवति श्रीमद् हनुमद् बाहुकम् इति तुलसीदासस्य ग्रन्थस्य अनुवादः कविना विहितः। अत्र हिंदी पाठः वर्तते, संस्कृतानुवादोऽपि वर्तते। पुनश्च पद्य कादम्बरी, वयं जानीमः कादम्बरी बहु कठिनं काव्यं वर्तते, कथा काव्यं वर्तते, जनाः साधारणतया सम्यक् अवगन्तुं न पारयन्ति। अत्र अस्माकं कविना तत्र सहज सरल भाषया संस्कृतानुवादः विहितः। देववाणी प्रतिष्ठान पक्षतः 2022 ख्रीष्टाब्दे प्रकाशितोऽयं ग्रन्थः। अत्र प्रेम नारायण द्विवेदिनः पौत्र सूर्यकान्त द्विवेदिनः ते अपि तेषां काव्यानाम् उपरि कार्यं कृतवन्तः। साधारणतः अस्माकम् आलोचकाः कथितवन्तः श्लोकान्त समये वा अन्त्याक्षरी समये तत्र वर्गस्य पंचम वर्णे संस्कृत भाषा श्लोकाः न उपलभ्यन्ते, परन्तु अत्र सूर्यकान्त द्विवेदिनः तत्र पंचम वर्णम् आधारीकृत्य बहून् श्लोकान् अत्र रचितवन्तः। अपि च एषां काव्यानाम् उपरि गवेषणा किं भवितुम् अर्हति, अस्मिन् प्रसङ्गे अस्माकं गवेषकानां महान् उपकारः कृतः अननिहाल गौतम महोदयैः। तत्र एतावत् पर्यन्तं यतोहि ते उक्तवन्तः तेषां कृतिः इदानीं सम्यक्तया लोकलोचनं वा दृष्टिपथं नायाति। इदानीं यावत् 3 शोधकार्याणि अभवन्। तथा यदि अस्माकं शोधछात्राः गवेषणं कर्तुम् इच्छन्ति तर्हि शास्त्रीय ज्ञानम् अर्थात् प्रेमनारायण द्विवेदिनः शास्त्रीय ज्ञानम् अधिकृत्य गवेषणं कर्तुम् अर्हन्ति। छन्दो ज्ञानं, कोश ज्ञानं, काव्यशास्त्रीय ज्ञानम्, अलङ्कारम् अधिकृत्य, पात्र विवेचनम् अधिकृत्य, अनुवाद शास्त्रम् अधिकृत्य गवेषणं कर्तुं प्रभवैः अत्र छात्राः। पुनश्च वैदिक सूक्तानां पद्यानुवादम् अधिकृत्य, कादम्बरी पद्यानुवादम् अधिकृत्य, शास्त्रीय पाण्डित्यं द्विवेदिनः शास्त्रीय पाण्डित्यम् अधिकृत्य गवेषणं कर्तुं प्रभवैः। पुनश्च रामायणस्य प्रभावः द्विवेदिनः काव्ये, अस्मिन् विषये अपि छात्राः गवेषणं कर्तुं पारयिष्यन्ति। सामाजिकहिताः द्विवेदिनः काव्ये, एषु विषयेषु अस्माकं शोधछात्राः अत्र ये संयोजिताः सन्ति, अस्माकं यद् लक्ष्यं, छात्राः किं कुर्वन्ति, गवेषणाः विषयं ते सम्यक्तया अन्वेष्टुं न पारयन्ति, समर्थाः न भवन्ति, कस्मिन् विषये ते गवेषणं करिष्यन्ति। अतः यदि अत्र ये सर्वे अस्माकं शोधछात्राः वा ये तावत् सन्ति सर्वे मार्गदर्शकाः यदि सम्यक् श्रुतवन्तः, मन्ये तेषां महान् उपकारः अभवत्। गौतम महोदयैः तेषां कृते महान् उपकारः विहितः इति हेतोः व्यासश्री परिवार पक्षतः अहं तेषां कृते साधुवादं कृतज्ञतां विनिवेदयामि। इदानीम् अत्र महत् सौभाग्यं, तत्र प्रारम्भात् अन्तिमं यावत् अत्र बहवः शोधछात्राः मार्गप्रदर्शकाः अत्र उपस्थिताः सन्ति। तेषां कृते इदानीम् आनुष्ठानिक धन्यवादम् अहं विज्ञापयामि। अत्र रायगंज विश्वविद्यालयस्य संस्कृत विभागस्य विभागीय अध्यक्षाः अतनु आढ्य महोदयाः संयोजिताः सन्ति। तत्र भुवनेश्वर तिवारी महोदयाः सन्ति, फरीदा मल्ला महोदयाः सन्ति, गगन चंद्र देव महोदयाः मम ज्येष्ठ भ्रातृकल्पाः तत्र पश्चिमबङ्गतः सन्ति। झारखण्डतः गतिकृष्ण पाणिग्राही महोदयाः सन्ति। मम मित्रमणयः नरनारायण दास महोदयाः अत्र संयोजिताः सन्ति। केरलतः नारायण नम्बोदरी महोदयाः सन्ति। पुनश्च मम मित्रमणयः प्रमोद कुमार षडङ्गी महोदयाः अपि अत्र संयोजिताः सन्ति। अस्माकम् आचार्यः प्रमोद चंद्र मिश्र महोदयाः ते प्रारम्भतः इदानीं यावत् संयोजिताः सन्ति। आचार्यः पूर्णचंद्र उपाध्याय महोदयाः, मातृकल्पः सावित्री सत्पथी महोदयाः, पुनश्च शैलेश तिवारी महोदयाः अत्र उपस्थिताः सन्ति। अत्र बहवः शोधछात्राः सन्ति, सुब्रत सरकार अपि च विश्वनाथ महातो इत्यादयः शोधछात्राः संयोजिताः सन्ति। अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदयाः अत्र संयोजिताः सन्ति। अतः
उपस्थितेभ्यः सर्वेभ्यः अहं साधुवादं कृतज्ञतां विनिवेदयामि। व्यासश्री परिवारपक्षतः विशेषतः ननिहाल गौतम महोदयानां कृते अहं साधुवादं विनिवेदयामि, यतः ते अस्माकम् आमन्त्रणं स्वीकृत्य अद्य अत्र आगत्य सम्यक्तया विषयम् अत्र उपस्थापितवन्तः। अस्तु, इदानीम् अहम् अस्माकं समन्वयक महोदयानाम् अनुरुन्धे आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति, यदि काचित् सूचना अस्ति तर्हि ते उपस्थापयन्तु, अन्यथा वयम् अग्रे गच्छामः। धन्यवादाः कुमार महला महोदय। वस्तुतः नोन्निहाल गौतम महोदयेन बहु सुन्दरतया एव प्रेमनारायण द्विवेदिनः काव्यकृतिषु गवेषणाधारः इति विषयमुल्लेख्य स्वकीयं वक्तव्यम् उपस्थापितवन्तः। वयं धन्यधन्याः कृतकृत्याश्च। आगामिनि भानुवासरे जयंत पाणिग्राही महोदयानां कृतिषु गवेषणाधारा इति विषयमुल्लेख्य अस्माकं गगनचन्द्र दे महोदय एव उपस्थापयिष्यन्ति। इदानीं समयोऽपि सञ्जातः। पुनश्च सर्वेषां धन्यवादं प्रदाय अहम् इदानीम् उमाकान्त पण्डा महोदयम् अनुरुन्धे यतो शान्ति। श्री गुरुभ्यो नमः। हरिः ओम्। ओम् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम् द्यौः शान्तिः, अन्तरिक्षं शान्तिः, पृथिवी शान्तिः, रापः शान्तिः, ओषधयः शान्तिः, वनस्पतय शान्तिः, विश्वे देवा शान्तिः, ब्रह्म शान्तिः, सर्वं शान्तिः, शान्तिरेव शान्तिः, सा शान्तिरेधि। ओम शान्तिः शान्तिः शान्तिः। ओम सर्वेभ्यो नमो नमः। अस्तु, प्रार्थना। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु निरामयाः, सर्वे भद्राण्यवतु मा कष्टं भवेत्। शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। संस्कृत जयतु व्यासाय।